लोकानुग्रह विग्रहस्य जगतां नाथस्य सत्या तस्यामराः रुक्मिण्याः सततं विवाह समये कुर्वन्तु वां मङ्गलम्। सावधान गटिमेलं गटिमेलं ॐ वंशीनाद विनोदनन्दितसुनन्दाद्यो न वन्द्यो महान् नन्दाद्यैरभिपूजितः परमया भक्त्या मुहुर्लालितः यः पूर्वं कमलेक्षणस्य कमलानाथस्य तस्यामलाः रुक्मिण्याः सततं विवाह समये कुर्वन्तु वां मङ्गलम्। सावधान सुमुहूर्ते कल्याणाद्रिधर्महोज्ज्वलभुजो ग्लौडिम्बशुम्भश्चिराः बिभ्रत्सत्यचराचरात्मजगतत्सर्वं सहास्यन्दनः क्षोणीभृन्निजमन्दिरो हरिपतिः क्षोणोधन कन्यावरः कल्याणोत्सवतत्परः स भवतां कुर्यात् सदा मङ्गलम्। सावधान लक्ष्मीशो भुवनत्रये निवसितो देवान् मनुष्योरगान् संस्थातुं करुणानिधिः करुणया मार्ताण्डवंशे ययौ कौसल्या निजगर्भसम्भवभृते जन्मस्य साधारणे जाते श्रीरघुनायकस्य जननं कुर्यादिदं मङ्गलम्। श्रीरामं जनकात्मजं सुरगुरुं प्रत्यङ्मुखं प्राङ्मुखं दोर्व्यामञ्जलिमञ्चितैश्च वनितामापूर्वमुक्ताफलैः नानारत्नविराजमानकलशैरानीयतं सागरात् सीताराघवयोर्विवाहसमये देयादिदं मङ्गलम्। सावधान जानक्याः कमलामलाञ्जलिपुटेयाः पद्मरागायिताः न्यस्ताराघवमस्तके च विलसत्कुन्दप्रसूनायिताः स्रस्ता श्यामलकायकान्तिकलिताया इन्द्रनीलायिताः मुक्तास्ताः शुभदा भवन्तु भवताः श्रीरामवैवाहिकाः। श्रीरामपत्नी जनकस्य पुत्री सीताङ्गना सुन्दरकोमलाङ्गी श्रीविष्णुपत्नी भुवनैकमाता वधूवराभ्यां वरदा भवन्तु। षष्ट्यष्टाशीतिसहस्राणां द्विजगुरुदैवत्यानाम् अष्टदिक्पालकनवग्रहसहितब्रह्मा विष्णुमहेश्वराणां भारते रमा पार्वती सहित हंसवृषभगरुडवाहनानां सच्चन्द्रनानाविदाम्बरभूषितानां भगवतः विनायकप्रसादेन सुतिथिं सुवारं सुनक्षत्रं सुयोगं सुकरणं सुचन्द्र ताराबलं सर्वे ग्रहाः शुभ एकादशस्थानफलदा वरदा भवन्तु। गट्टि चप्पट्लु ध्रुवन्ते राजा वरुणो